ओम श्री गणेशाय नमः। श्री शनि कवचम् अस्य श्री शनैश्चर कवच स्तोत्र मंत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता सीं शक्तिः सुकीलकं शनैश्चर प्रीत्यर्थं जपे विनियोगः। नीलांबरो नीलवपुः किरीटी ग्रद्दश्चितत्रासकरो धनुष्मान् चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठः भुजौ पातु महाभुजा। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातु स्थितस्तथा। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। परौ मन्दगतिस्पातु सर्वाङ्ग पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थाने गतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्येण पुरा जन्म लग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु। नीलांबरो नीलवपुः किरीटी ग्रद्दश्चितत्रासकरो धनुष्मान् चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठः भुजौ पातु महाभुजा। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातु स्थितस्तथा। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। परौ मन्दगतिस्पातु
सर्वांग पातु पिप्पलः अंगोपांगानि सर्वाणि रक्षेण मे सूर्यनंदनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजः व्ययजन्मद्वितीयस्थो न मृत्युस्थानगतोऽपि वा कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येण पुरा जन्म लग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु नीलाम्बरो नीलवपुः किरीटी ग्रद्दश्चितत्रासकरो धनुष्मान् चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्येरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासान्वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठः भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु स्थितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा परौ मन्दगतिस्पातु सर्वांग पातु पिप्पलः अंगोपांगानि सर्वाणि रक्षेण मे सूर्यनंदनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजः व्ययजन्मद्वितीयस्थो न मृत्युस्थानगतोऽपि वा कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येण पुरा जन्म लग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु नीलाम्बरो नीलवपुः किरीटी ग्रद्दश्चितत्रासकरो धनुष्मान् चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्येरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासान्वैवस्वतः पातु मुखं मे भास्करः सदा
स्निग्धकण्ठश्च मे कण्ठा भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु स्थितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा परौ मन्दगतिस्पातु सर्वाङ्ग पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजः व्ययजन्मद्वितीयस्थो न मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येण पुरा जन्म लग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु नीलाम्बरो नीलवपुः किरीटी ग्रद्दश्चितत्रासकरो धनुष्मान् चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्येरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासान्वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठा भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु स्थितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा परौ मन्दगतिस्पातु सर्वाङ्ग पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजः व्ययजन्मद्वितीयस्थो न मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येण पुरा जन्म लग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु नीलाम्बरो नीलवपुः किरीटी ग्रद्दश्चितत्रासकरो धनुष्मान् चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य
शौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासान्वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठः भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु स्थितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा परौ मन्दगतिः पातु सर्वाङ्ग पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजः व्ययजन्मद्वितीयस्थो न मृत्युस्थानगतोऽपि वा कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येण पुरा जन्म लग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु नीलाम्बरो नीलवपुः किरीटी ग्रद्दश्चितत्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासान्वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठः भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु स्थितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा परौ मन्दगतिः पातु सर्वाङ्ग पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजः व्ययजन्मद्वितीयस्थो न मृत्युस्थानगतोऽपि वा कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्
इत्येतत् कवचं दिव्यं शौर्येण पुरा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु। नीलाम्बरो नीलवपुः किरीटी ग्रद्दश्चितत्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्येरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठः भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु स्थितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा परौ मन्दगतिः पातु सर्वाङ्ग पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजः। व्ययजन्मतृतीयस्थो मृत्युस्थाने गतोऽपि वा कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्येण पुरा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु। नीलाम्बरो नीलवपुः किरीटी ग्रद्दश्चितत्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्येरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठः भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु स्थितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा परौ मन्दगतिः पातु सर्वाङ्ग पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि
रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थाने गतोऽपि वा कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येण पुरा जन्म लग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु नीलाम्बरो नीलवपुः किरीटी ग्रद्दश्चितत्रासकरो धनुष्मान् चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासान्वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठः भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु स्थितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा परौ मन्दगतिस्पातु सर्वाङ्ग पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थाने गतोऽपि वा कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येण पुरा जन्म लग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु नीलाम्बरो नीलवपुः किरीटी ग्रद्दश्चितत्रासकरो धनुष्मान् चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजः नासान्वैवस्वतः पातु मुखं मे भास्करः सदा
स्निग्धकण्ठश्च मे कण्ठा भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वस्थितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा परौ मन्दगतिस्पातु सर्वाङ्ग पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थाने गतोऽपि वा कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येण पुरा जन्म लग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः।